हरि ओं छात्राः, संवेदमालिकां प्रति सर्वेषां हार्दं स्वागतम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। पाणिनिमहर्षिं नमस्कृत्य अद्य व्याकरणपाठस्य आरम्भं करोमि। तिङन्तः। तिङन्तं नाम किं? सुप् तिङन्तं पदम् इति पाणिनिमहर्षिः अवदत्। अर्थात् तिङन्तस्य सुबन्तस्य च पदम् इति संज्ञा भवति। तिङन्तं नाम क्रियापदं। वाक्यरचना अवसरे क्रियापदम् अनिवार्यं वर्तते। वाक्यं नाम किं? वाक्यं नाम कर्तृ कर्म क्रियापदम् एतेषां समूह एव वाक्यम्। इदानीं वयं क्रियापदं नाम किं, संस्कृतभाषायां तस्य पात्रं किम् इत्यादीन् विचारान् विविध उदाहरणद्वारा अवलोकयामः। अस्तु वा छात्राः? पश्यतु, इदानीं बालकः गच्छति, गमनक्रिया गच्छति, बालकः गच्छति। बालकः आगच्छति, बालकः किं करोति? बालकः आगच्छति। बालकः पठति, बालकः किं करोति? बालकः लिखति। बालकः पिबति, बालकः जलं पिबति। बालिका खादति। अत्र पश्यतु छात्राः, अत्र बालकः पिबति, बालिका खादति। बालकः खादति, बालिका खादति। अत्र क्रियापदे लिङ्गभेदः नास्ति। बालकः खादति, बालिका खादति। कन्नडभाषायाम् ಅವಳು ತಿನ್ನುತ್ತಾಳೆ, ಅವನು ತಿನ್ನುತ್ತಾನೆ, परन्तु संस्कृते बालिका खादति, बालकः खादति। क्रियापदे लिङ्गभेदः न भवति, ज्ञातः वा? बालकः क्रीडति, पश्यतु किं करोति? क्रीडति। बालकः उत्तिष्ठति, बालकः उपविशति। बालकः किं करोति छात्राः? बालकः धावति। कुत्र धावति? धावति, बालकः धावति। बालः किं करोति? बालः तरति, जले तरणं करोति। स्विम्मिङ्ग् नाम तरति, तरणं करोति, तरति। ओ बालिका हसति, बालिका किं करोति? बालिका हसति। शिशुः किं करोति? शिशुः रोदिति, शिशुः रोदनं करोति, रोदिति। पुष्पं विकसति, पुष्पं विकसति। बालिका नृत्यति, बालिका गायति, बालकः गायति, सुष्मा गायति। ज्ञातः वा? तत्र लिङ्गभेदः नास्ति। बालकः, सुष्मा, राधिका, राजा, रमेश, श्रीकान्तः सर्वे गायति। रम्या गायति, रामा गायति। सा कर्तयति, सः पश्यति, सा कर्तयति, सः पश्यति। महिला किं करोति? महिला धावति, महिला धावति। एका महिला धावति। अत्र पश्यतु, महिलाः, महिलाः किं कुर्वन्ति? महिलाः धावन्ति, महिलाः धावन्ति। धावति, धावन्ति बहुवचनरूपं। धावति एकवचनं, धावन्ति बहुवचनं। बालः किं करोति? बालः क्रीडति। बालाः किं कुर्वन्ति? बालाः क्रीडन्ति। बालाः, पश्यतु, बालाः क्रीडन्ति। बालः किं करोति? अत्र बालः हसति, बालः हसति। बालकाः किं कुर्वन्ति? बालाः किं कुर्वन्ति? बालाः हसन्ति, बालाः हसन्ति। अत्र पश्यतु, बालाः अत्र एकवचनं लिखति, पठति, क्रीडति, कूर्दति,
पिबति स्नाति पश्यति गच्छति बहुवचनं पश्यामः वदन्ति वा लिखति लिखन्ति पठति पठन्ति क्रीडति क्रीडन्ति कूर्दति कूर्दन्ति लेखनीं कर्गजं स्वीकृत्य लिखन्तु छात्राः पेपर् मध्ये लिखन्तु पिबति किं भवति पिबन्ति स्नाति स्नान्ति स्नाति मीन्स् स्नानं करोति स्नाति स्नान्ति बालाः स्नान्ति बालः स्नाति पश्यति पश्यन्ति पश्यति अहं पश्यामि स पश्यति बालकः पश्यति बालकाः पश्यन्ति गच्छति गच्छन्ति तिङन्तं नाम किं प्रथमप्रत्ययस्य आदि अक्षरं तथा अन्तिमप्रत्ययस्य अन्तिम अक्षरं तिङ् इति भवति एते प्रत्ययाः धातुभ्यः विधीयन्ते धातु नाम किं छात्राः धातु नाम किं धातु नाम क्रियापदस्य मूलरूपं धातुः इति कथ्यते क्रियापदस्य मूलरूपं पठति इति अस्ति पट् धातु खादति इति अस्ति खाद् धातु क्रियापदस्य मूलरूपं धातुः इति कथ्यते अत्र पश्यतु धातुः विकरणप्रत्ययः आख्यातप्रत्ययः तदा क्रियापदं भवति अत्र तिङन्तमेव क्रियापदम् इति व्यवहारं कुर्वन्ति तिङन्तमेव क्रियापदं पश्यतु अत्र पट् इति धातु अ इति विकरणप्रत्ययः ति इति आख्यातप्रत्ययः पठति बालकः किं करोति पठति अत्र पश्यतु क्रियापदं नाम कर्ता यत् कार्यं करोति तत् कार्यं पदरूपेण वर्णयति प्रायः 2000 सन्ति धातवः इत्युक्ते क्रियापदस्य मूलरूपम् इति उक्तं न वा तादृशधातवः 2000 सन्ति ते 10 गणेषु विभक्ताः सन्ति पठनार्थं सुलभं भवतु इति 10 गणेषु विभक्ताः भवन्ति एते पुनः परस्मैपदिनः आत्मनेपदिनः उभयपदिनः इति त्रिधा विभक्ताः भवन्ति परस्मैपदी आत्मनेपदी उभयपदी एतेषां क्रियापदानां पुनः 3 पुरुषाः भवन्ति ते के प्रथमपुरुष मध्यमपुरुष उत्तमपुरुष भवन्तः जानन्ति कन्नडे अपि अस्ति प्रथमपुरुष मध्यमपुरुष उत्तमपुरुष आङ्ग्लभाषायाम् अस्ति न वा फस्ट् पर्सन् सेकेण्ड् पर्सन् थर्ड् पर्सन् इति तथैव एतेषां 3 वचनानि भवन्ति एकवचनं द्विवचनं बहुवचनम् अन्य सर्वत्र एकवचनं बहुवचनं भवन्ति परन्तु संस्कृते मात्र द्विवचनम् अपि भवन्ति एकवचनम् एकः अस्ति चेत् एकवचनं द्वौ भवतः चेत् इಬ್ಬರಿದ್ದಾಗ द्विवचनं इಬ್ಬರಿಗಿಂತ ಜಾಸ್ತಿ ಇದ್ದಾಗ ಬಹುವಚನಂ ಅಥವಾ धातुभिः या क्रिया प्रतिपाद्यते तस्याः 3 कालाः भवन्ति भवन्तः जानन्ति न वा कालाः ते के वर्तमानकालः भविष्यत्कालः भूतकालः वर्तमानकालः पठति भविष्यत्कालः पठिष्यति भूतकालः अपठत् प्रेजेंट टेन्स फ्यूचर टेन्स पास्ट टेन्स इति वदति न वा तथैव अत्र 2000 धातवः सन्ति इति उक्तं 10 गणेषु विभक्तम् इति उक्तं पश्यतु सर्वेषामपि धातूनां कालादि अर्थप्रतिपादनार्थं 10 लकाराः भवन्ति 10 लकाराः लट् वर्तमाने लेट् वेदे भूते लुङ् लङ् लिटस्तथा विद्यादि आशिषोस्तु लिङ् लोटौ लृट् लृट् लुट् च भविष्यति लट् लकारं वर्तमानकाले उपयोगं कुर्मः भूते लुङ् लङ् लिट् लेट् लकारं केवलं वेदे मात्र उपयोगं कुर्मः अग्रे भवन्तः अभ्यासं कुर्वन्ति छात्राः 9ಮ 10मः अस्तु वा पश्यतु वर्तमानकाले धातोः लट् लकारः भवति लट् लकारः वर्तमानकाले पठति एतत् सर्वम् आज्ञा प्रार्थना इत्यादिषु अर्थेषु धातोः लोट् लकारः भवति गच्छतु पठतु इति आज्ञां कुर्मः स्वीकरोतु प्रार्थनां कुर्मः ददातु स्वीकरोतु इति प्रार्थनां कुर्मः तद्
आज्ञा प्रार्थना द्वयमपि लोट् लकारः भवति इत्यादिषु अर्थेषु धातोः लोट् लकारः भवति भूतकाले लङ् लकारः भवति भूतकाले लङ् लकारः भवति अत्र पश्यतु इदानीम् अहम् उक्तवती पुरुषत्रयं प्रथमपुरुष मध्यमपुरुष उत्तमपुरुष इति प्रथमपुरुष पश्यतु संस्कृतस्य एक वैशिष्ट्यम् इत्युक्ते प्रथमपुरुषे आङ्ग्लभाषायां फस्ट् पर्सन् इत्युक्ते ऐ मी एतत् सर्वं फस्ट् पर्सन् भवति परन्तु संस्कृते इत्युक्ते अस्माकं प्रादेशिकभाषासु सर्वासु भाषासु तथैव भवति वयम् अतिथिदेवो भव इति वदामः फस्ट् प्रिफरेन्स् कस्य दद्मः अतिथि कोऽपि अतिथि आगच्छति चेत् प्रथमं मनेಗೆ ಬಂದೋರಿಗೆ ಫಸ್ಟ್ ಕೊಡ್ತೀವಿ ಅಲ್ವಾ ನಾವೇ ಫಸ್ಟ್ ತಿಂತೀವ ಇಲ್ಲ ಅಲ್ಲ ಫಸ್ಟ್ ಮನೆಗೆ ಬಂದೋರಿಗೆ ಆಮೇಲೆ ಗೃಹಿಣಿ ಕಿಂ ಕರೋತಿ ಮನೆಗೆ ಬಂದೋರಿಗೆ ಫಸ್ಟು ಆಮೇಲೆ ಗಂಡ ಮಕ್ಕಳಿಗೆ ತ್ವಂ ಅನಂತರಂ ಅಹಂ ಕೊನೆಗೆ ತಾನು ತಿನ್ನುವಂಥದ್ದು ಏವಂ ಪ್ರಥಮಪುರುಷ ಇತ್ಯುಕ್ತೆ ಅತ್ರ ಥರ್ಡ್ ಪರ್ಸನ್ ಸ್ಮರಂತು ಆಂಗ್ಲಭಾಷಾಯಾಂ ಫಸ್ಟ್ ಪರ್ಸನ್ ಇತ್ಯುಕ್ತೆ ऐ परन्तु संस्कृते अन्य प्रादेशिकभाषासु प्रथमपुरुष इत्युक्ते थर्ड पर्सन् अतः रामः सीता मित्रं नपुंसकलिङ्गं रामः विसर्गस्ति पुल्लिङ्गं सीता स्त्रीलिङ्गं मित्रं नपुंसकलिङ्गं भवान् भवतः नाम किं भवान् बालकः भवान् छात्रः भवती विद्यार्थिनी भवान् पुरुषः भवती बालिका एवं क्रियापदम् अत्र पठति अत्र क्रियापदं वर्तमानकाले किं भवति पठति इति भवति अथवा अत्र रामः अपि पठति सीता अपि पठति मित्रमपि पठति भवान् अपि पठति भवती अपि पठति इत्येव भवति मध्यमपुरुषस्य वाक्यप्रयोगः मध्यमपुरुष कर्तृ त्वं सेकेण्ड् पर्सन् इति उक्तं मध्यमपुरुष क्रियापदं पठसि त्वं पठसि यदा त्वम् आगच्छति तद् पठसि इति भवति उत्तमपुरुष अहम् उत्तमः नाम अतः अहं यदा आगच्छति उत्तमः अहम् उत्तमः इति चिन्तयतु तदा पठामि यदा अहम् इति आगच्छति पठामि मी इति स्मरन्तु पठामि अहं लिखामि अहं पश्यामि अहं वदामि अहं यदा आगच्छति मी भवति त्वं यदा आगच्छति सी थर्ड पर्सन बालकः पठति रामः पठति महेशः पठति रमेशः पठति इति त्वं पठसि अहं पठामि यदा अहम् आगच्छति पठामि अत्र पश्यतु बालकः अत्र क्रियापदं नृत्यति इति स्वीकृतं नर्तनं करोति जानाति न वा नृत्यति बालकः नृत्यति बालिका नृत्यति भवान् नृत्यति भवती नृत्यति त्वं नृत्यसि अहं नृत्यामि यदा अहम् आगच्छति नृत्यामि अन्य सर्वत्र वर्तमानकाले लट् लकारे ति ति प्रयोगं त्वं यदा आगच्छति सि अहं यदा आगच्छति मी प्रयोगं भवति अतः प्रथमपुरुषस्य वाक्यप्रयोगम् एकवारं पश्यामः छात्राः प्रथमपुरुषस्य वाक्यप्रयोगम् इदानीम् उक्तं त्रिवचनं नाम त्रीणि वचनानि सन्ति एकवचनं द्विवचनं बहुवचनम् एकवचनं मध्ये किं भवति बालकः पाठं पठति पठति कः पठति बालकः पठति किं पठति पाठं पठति द्विवचनं किं भवति बालकौ पाठं पठतः बालकौ द्विवचनं रामः रामौ रामाः बालकः बालकौ बालकाः विभक्तिं जानन्ति न वा छात्राः द्विवचनं बालकौ पाठं पठतः बहुवचनं किं भवति बालकाः पाठं पठन्ति बालकाः बहुवचनं पाठं पठन्ति इत्युक्ते युष्मद् अस्मद् शब्दौ विहाय अन्यत्र सर्वत्रापि प्रथमपुरुषे एव भवति रामः भवतु सीता भवतु भवान् भवतु भवती भवतु अत्र युष्मद् इत्युक्ते त्वं युवां यूयम् अस्मद् इत्युक्ते अहम् आवां वयम् एतद् विहाय ಇದನ್ನು ಬಿಟ್ಟು अन्यत्र सर्वत्रापि ಎಲ್ಲ ಕಡೆ प्रथमपुरुष एव भवति प्रथमपुरुषः ज्ञातः न वा हा अत्र मध्यमपुरुष पश्यतु एकवचनं किं त्वं पाठं पठसि द्विवचनं युवां पाठं पठतः बहुवचनं किं भवति यूयं पाठं पठथ
पठसि पठतः पठत त्वं पठसि युवां पठतः यूयं पठथ। यदा युष्मत् शब्दस्य प्रथमा विभक्तिः कर्तृस्थाने भवति तदा मध्यमपुरुषे एव क्रियापदं भवति। पश्यतु, तत्र प्रथमविभक्ति त्वम् इति अस्ति। त्वं यदा भवति प्रथमविभक्ति त्वं, युवां यूयं नाम प्रथमविभक्ति। त्वं यदा भवति पठसि, युवां पठतः, यूयं पठत, एवं त्वं युवां यूयम् एतस्य उपयोगः करणीयः। उत्तमपुरुषस्य वाक्यप्रयोगः पश्यतु, एकवचनम् अहं पाठं पठामि, आवां नाविಬ್ಬರು पाठं पठावः, वयं पाठं पठामः, पठामि पठावः पठामः, अहं पठामि, आवां पठावः, वयं पठामः, वयं पाठं पठामः, वयं क्रीडामः, वयं शृण्मः, वयं पश्यामः। यदा अस्मत् शब्दस्य प्रथमा विभक्तिः कर्तृस्थाने भवति, अस्मत् शब्दः इत्युक्ते अहम्, आवां, वयं, तदा उत्तमपुरुषे एव क्रियापदं भवेत्। उत्तमपुरुषे इत्युक्ते पठामि पठावः पठामः, यदा अहम् आगच्छति पठामि, आवां पठावः, वयं पठामः। ये पट् धातु लट् लकार, अहम् उक्तवती परस्मैपदी आत्मनेपदी उभयपदी इति। अद्य वयं परस्मैपदं पश्यामः वा। पट् धातु लट् लकार, प्रथमपुरुषे किं भवति? एकवचने पठति, द्विवचने पठतः, बहुवचने पठन्ति, मध्यमपुरुषे पठसि पठतः पठत, उत्तमपुरुषे पठामि पठावः पठामः। एवमेव कण्ठपाठ करणीयं छात्राः। कथं वदति? प्रथमपुरुष पट् धातु लट् लकारः, पठति पठतः पठन्ति, पठसि पठथः पठथ, पठामि पठावः पठामः, एवमेव कण्ठपाठ करणीयं। तत् प्रथमपुरुषं मध्यमपुरुषं उत्तमपुरुषम् इति जानन्ति भवन्तः, अण्डर्स्टुड् तद्। अन्यदेकक्रियापदं पश्यामः। हसति, हासः भवति न, हसति हसति, प्रथमपुरुषे हसति हसतः हसन्ति, मध्यमपुरुषे किं भवति वदतु? त्वं युवां यूयं, हससि हसथः हसथ, उत्तमपुरुष अहम्, आवां, वयं, हसामि हसावः हसामः। एकवारं वदामः छात्राः, एकवारं वदन्तु। हसति हसतः हसन्ति, हससि हसतः हसथ, हसामि हसावः हसामः, एवमेव प्रतिदिनं कण्ठपाठं कुर्वन्तु। ज्ञातः वा? इदानीं वर्तमानकाले, लट् लकार इत्युक्ते वर्तमानकाले, ज्ञातः न वा? इदानीम् अद्य गच्छति, अद्य टुडे, इवत्तु, अद्य हसति, अद्य शालां गच्छति, बालकः गच्छति, बालकः श्वः नाळे किं भवति? गमिष्यति, भविष्यत्कालरूप, लृट् लकार इति वदति, भविष्यत्कालं लृट् लकार इति वदति। सः नवम्बर् मासे कर्नाटकराज्योत्सवम् आचरिष्यति, सः मैसूरुनगरं गमिष्यति, परश्वः सोमवासरे शालां न गमिष्यति, कोविड् भयं नाम छात्राः। सः श्वः मसालादोसां खादिष्यति, सः खादिष्यति, त्वं खादिष्यसि, अहं खादिष्यामि, अहं मसालादोसां खादिष्यामि, वयं दोसां खादिष्यामः, वयं दोसां खादिष्यामः। ज्ञातः वा? खादिष्यति, खादिष्यतः, खादिष्यन्ति, बालकः खादिष्यति, बालकौ खादिष्यतः, बालकाः खादिष्यन्ति। एतद् लृट् लकाररूपं भविष्यत्काले। पठति पठिष्यति, गच्छति गमिष्यति, खादति खादिष्यति,
अथवा लिखति लेखिष्यति एवमेव रूपं भवति। प्रथमपुरुषे खादिष्यति खादिष्यतः खादिष्यन्ति, मध्यमपुरुषे खादिष्यसि खादिष्यतः खादिष्यथ, उत्तमपुरुषे खादिष्यामि खादिष्यावः खादिष्यामः। अत्र मध्यमपुरुषे पश्यतु खादिष्यथः द्विवचन, खादिष्यथ विसर्गमात्रव्यत्यासः अस्ति। किञ्चित् मनसि स्थापयतु छात्रः। खादिष्यसि खादिष्यथः खादिष्यथ। अत्र प्रथमपुरुषद्विवचने खादिष्यतः तद् अल्पप्राणः अस्ति, मध्यमपुरुषद्विवचने महाप्राणः अस्ति, तदेव व्यत्यासः। इदानीम् अन्यदेकं पश्यामः, भविष्यति। जीवने अग्रे किं भविष्यति छात्राः? किं भविष्यति? भवान् वदतु, किं भविष्यति भवान्? शिक्षकः भविष्यति, उत्तमं। भवान् वैद्यः भविष्यति वा? उत्तमं। विज्ञानी भविष्यति, अहं भविष्यामि, अहं वैद्या भविष्यामि, अहं प्रधानमन्त्री भविष्यामि, न तव? वयम् उत्तमनागरिकाः भविष्यामः, उत्तमप्रजाः भविष्यामः। एकवारं वदामः। प्रथमपुरुष भविष्यति भविष्यतः भविष्यन्ति भविष्यसि भविष्यथः भविष्यथ भविष्यामि भविष्यावः भविष्यामः। आता न वा? अग्रे गच्छामः। अत्र पश्यतु, बालकः अत्र गच्छति, बालकः पठति, बालकः लिखति, बालकः खादति, बालकः पिबति, बालकः क्रीडति। एतत् त्वम् आगच्छति, त्वं गच्छसि, त्वं पठसि। वदतु छात्राः, त्वं लिखसि, त्वं खादसि, त्वं पिबसि, त्वं क्रीडसि। यदा अहम् आगच्छति, अहं गच्छामि, अहं पठामि, अहं लिखामि, अहं खादामि, अहं क्रीडामि। ज्ञातं न वा? ति सि मि। इदानीम् एकं कथां पश्यामः छात्राः। एकं कथां, चतुरः काकः। भवन्तः यदा लघु आसीत् तदेव ज्ञातवन्तः, एतां कथां जानन्ति। एकवारं पुनः संस्कृते वदामः। एकः ग्रामः अस्ति, तत्र एकः चतुरः काकः निवसति। एकदा ग्रीष्मकालः, बेसिಗೆकालः, तापयति सूर्यस्य, नाम काकः त्रश्यति, किन्तु जलं कुत्रापि नास्ति। अत्र पश्यतु, रक्तवर्णस्य अस्ति न वा? रेड् कलर् अल्लि हैलैट् माडिदेल्ल क्रियापदम्। एकवारम् अवधानं ददातु छात्राः। जलं कुत्रापि नास्ति, कुत्रापि जलं नास्ति। काकः किं करोति? काकः पश्यति, अत्र पश्यति, तत्र पश्यति, सर्वत्र पश्यति, कुत्रापि जलं नास्ति। सः सर्वत्र अटति, पश्यतु अटति, सर्वत्र अटति काकः, कुत्रापि जलं नास्ति। काकः एकत्र पश्यति, तत्र घटः अस्ति, घटस्य अन्तः स्वल्पम् एव जलम् अस्ति। काकः चिन्तयति, हा हन्ता, अत्र किञ्चित् जलमेव अस्ति, अहं किं करोमि इति पश्यतु। काकः चिन्तयति, काकः उपायं चिन्तयति। सः सर्वत्र शिलाखण्डं पश्यति, कल्लु शिलाखण्डं। सः एकं शिलाखण्डं स्वीकरोति, घटस्य अन्तः क्षिपति, पुनः गच्छति, उड्डयति, एकं शिलाखण्डं स्वीकरोति, घटस्य अन्तः क्षिपति, एवं पुनः पुनः शिलाखण्डं क्षिपति। तदा किं भवति? जलम् उपरि आगच्छति, जलम् उपरि। काकः जलं पिबति, काकस्य सन्तोषः, बहु सन्तोषः भवति। सः स्वनिडं गच्छति, नाम काकः जलं पिबति, नाम तथा वयमपि
संस्कृतजलं पिबामः छात्राः, अस्तु वा? वयं संस्कृतकथाम् इदानीम् उक्तं, संस्कृतजलं पिबामः, सन्तोषः भवति न वा छात्राः? भवन्तः जानन्ति कथां, तत् संस्कृते श्रुतं पठितम्, एवमेव संस्कृतस्य अभ्यासं कुर्वन्तु छात्राः, अस्तु वा? अग्रे गच्छामः। पुनर्मननं पश्यतु छात्राः, उचितम् उत्तरं चित्वा लिखत। अत्र इदानीं कृतः पाठः एव अत्र प्रश्नाः सन्ति, पश्यामः। क्रियापदानां मूलरूपम् एवं कथ्यते। किं कथ्यते? सुबन्त वा? नास्ति। तिङन्त वा? नास्ति। उपसर्ग वा? नास्ति। किं कथ्यते? धातुः। क्रियापदस्य मूलरूपं धातु एवं कथ्यते। वर्तमानकाले धातु अयं लकारः भवति। वदन्तु, वर्तमानकाले लङ् नास्ति, लट् नास्ति, लोट् नास्ति, लट्। वर्तमानकाले धातोः लट् लकारः भवति। हसिष्यति, अस्य बहुवचनरूपम् इदं भवति, पश्यामः। किं भवति? हसिष्यन्ति, हसिष्यति, हसिष्यन्ति। संस्कृतभाषायां प्रायः एतावन्तः धातवः सन्ति। कति धातवः? वदन्तु, कति धातवः? 200 धातवः सन्ति। क्रियापदस्य नामान्तरम् इदं भवति। किं? सुबन्तं न, प्रत्ययेन तिङन्तं। क्रियापदस्य नामान्तरं तिङन्तं भवति। छात्राः, इदानीं वयं गृहकार्यं पश्यामः। गृहकार्ये किं दत्तं? बहुवचनरूपाणि लिखन्तु। सिंहः गर्जति, गर्जनं करोति न वा? सिंहः गर्जति। बहुवचनरूपाणि लिखन्तु। किं भवति? सिंहाः गर्जन्ति, तद् भवन्तः लिखन्तु। बालकः हसति, वानरः कूर्दति, कूर्दति इत्युक्ते जम्पिङ्ग्। व्याघ्रः धावति, तत्र बालकः धावति, तथैव व्याघ्रः धावति। नदी वहति, नदी वहति। फलं पतति, फलं वृक्षतः फलं पतति। भारवाहकः वहति, भारवाहकः वहति। मार्जारः कूर्दति, मार्जारः इत्युक्ते बेक्कु, कूर्दति, जम्प् करोति न वा? छात्रः चिन्तयति, बालकः सत्यं वदति। अत्र भवन्तः बहुवचनरूपाणि लिखन्तु छात्राः, ज्ञातः वा? अस्तु छात्राः, इतोपि अग्रे पाठाः सन्ति, शिक्षकाः आगच्छन्ति, भवन्तं पाठयन्ति। व्याकरणपाठम् एषः पाठः अपि अग्रे, इदानीं लट् लकार ज्ञातम्, अग्रे लङ् लकार, लोट् लकार, एतत् सर्वं जानीमः, अस्तु वा? अस्तु छात्राः, सम्यक् अभ्यासं करोतु। अत्र यद् पाठयन्ति तत् सर्वं सम्यक् लिखन्तु, पुस्तके लिखन्तु, अभ्यासं कुर्वन्तु। शाला कदा भवति वा न जानीमः, अतः सम्यक् अभ्यासं लिखित्वा अभ्यासं कुर्वन्तु। अस्तु छात्राः, धन्यवादः। इतोपि अभ्यासं कुर्वन्तु। शुभं भूयात्। जयतु संस्कृतं, जयतु भारतम्।